आदित्य हृदयम् ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपागम्याबवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वानरीन् वत्स समरे विजिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपेन्नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापति महेन्द्रो दनदः कालो यमः सोमो ह्यः पाम्पतिः पितरो वसवः साध्या हस्विनौ मरुतो मनुः वायुर्नभिः प्रजाः प्राण ऋतुकर्ता प्रभाकरः आदित्य सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः विश्वरेता दिवाकरः हरिदस्वसहस्राक्षि सप्तसप्तिर्मरीचिमान् तिमिरोन्मदनस्यम्भुः स्रष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भस्थितिरो सवनो भास्करो रविः अग्निगर्भोदितेः पुत्र शङ्खः शिशिरनाशनः व्योमनादस्तमो भेदी ऋग्यजुसामवारगः वृष्टिरपां मित्रो विन्ध्यवीदी प्लवङ्गमः आतपिमण्डली मृत्युः पिङ्गलसर्वतापनः रविर्विश्वो महातेजा रक्तः सर्वोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तुते नमः पूर्वाय गिरये पश्चिमाद्रायै नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय तारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानामच्युतेशाय सूर्यादित्याय वर्चसे अश्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमग्नाय शत्रुघ्नाय पितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः सप्तचामीकराभाय हरये विश्वकर्मणे नमस्ते मोभिघ्नाय रवये लोकसाक्षिणे नाशाय तेषाभूतं तदैव सृजति प्रभुः यत्येषा तपत्येषा वर्षत्येषा गभस्तिभिः येषु जागर्ति भूतेषु परिनिष्ठितः एव चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च तथवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एषे रविः प्रभुः एवमापश्कृत्येषु कान्तारेषु भयेषु च कीर्तयान् पुरुषः कस्मिन्नावसीदति राघव पूजयस्वयेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं त्यक्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं
वदिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यदागतम् एतत् श्रुत्वा महातेज नष्टशोकः भवत्तदा कारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा सुपरं हर्षमवाप्तवान् विराचम्य शुचिर्भूत्वा धनुराधाय वीर्यवान् रावणं प्रेक्ष्य पृष्ठात्मा युद्धाय समुपागमत् सर्वयत्नेन महातवदे तस्य धृतो भवत् अधरविर अवदन् निरीक्ष्य रामं मुदिरामणः परमं प्रहृष्यामाणः निशिचरपतिसंक्षयं विदत्वा सुरगणमध्यगतो वचस्वरेति. Sorry, Mataji, if any mistakes are